श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षडशीतितमः सर्गः। अथ तस्याम् अवस्थायाम् लक्ष्मणम् रावणानुजः परेषाम् अहितं वाक्यम् अर्थसाधकमब्रवीत्। यदेतद्राक्षसानीकम् मेघश्यामम् विलोक्यते एतदायोध्यताम् शीघ्रम् कपिभिः पादपायुधैः। अस्यानीकस्य महतः भेदने यत लक्ष्मण राक्षसेन्द्रसुतोऽप्यत्र भिन्ने दृश्यो भविष्यति। स त्वम् इन्द्राशनिप्रख्यैः शरैरवकिरन् परान् अभिद्रवाशु यावद्वै नैतत् कर्म समाप्यते। जहि वीर दुरात्मानं मायापरम् अधार्मिकम् रावणिं क्रूरकर्माणं सर्वलोकभयावहम्। विभीषणवचः श्रुत्वा लक्ष्मणः शुभलक्षणः ववर्ष शरवर्षाणि राक्षसेन्द्रसुतं प्रति। वृक्षाः शाखामृगाश्चापि द्रुमाद्रिनखयोधिनः अभ्यधावन्तसहिताः तदनीकम् अवस्थितम्। राक्षसाश्च सितैर्बाणैः असिभिः शक्तितोमरैः उद्यतैः समवर्तन्त कपिसैन्यजिघांसवः। स सम्प्रहारस्तुमुलः सञ्जग्ने कपिरक्षसाम् शब्देन महता लङ्काम् नादयन् वै समन्ततः। शस्त्रैश्च बहुधाकारैः सितैर्बाणैश्च पादपैः उद्यतैर्गिरिशृङ्गैश्च घोरैराकाशमावृतम्। ते राक्षसा वानरेषु विकृताननबाहवः निवेशयन्तः शस्त्राणि चक्रुस्ते सुमहद्भयम्। तथैव सकलैर्वृक्षैः गिरिशृङ्गैश्च वानराः अभिजघ्नुर्विजघ्नुश्च समरे राक्षसर्षभान्। वृक्षवानरमुख्यैश्च महाकायैर्महाबलैः रक्षसां वध्यमानानां महद्भयमजायत। स्वमनीकं विषण्णन्तु श्रुत्वा शत्रुभिरर्दितम् उदतिष्ठत दुर्धर्षः सत्कर्मण्यननुष्ठिते। वृक्षान्धकारात् निर्गत्य जातक्रोधः स रावणिः आरुरोह रथं सज्जं पूर्वयुक्तं स राक्षसः। स भीमकार्मुकधरः कालमेघसमप्रभः रक्तास्य नयनः क्रुद्धः बभौ मृत्युरिवान्तकः। दृष्ट्वैव तु रथस्थं तं पर्यवर्तत तद्बलम् रक्षसां भीमवेगानां लक्ष्मणेन युयुत्सताम्। तस्मिन् काले तु हनुमान् उद्यम्य सुदुरासदम्
धरणीधरसङ्काशः महावृक्षम् अरिन्दमः स राक्षसानां तत्सैन्यम् कालाग्निरिव निर्दहन् चकार बहुभिः वृक्षैः निस्सङ्गं युधि वानरः विध्वंसयन्तं तरसा दृष्ट्वैव पवनात्मजं राक्षसानां सहस्राणि हनुमन्तम् अवाकिरन् सितशूलधराः शूलैः असिभिश्चासिपाणयः शक्तिभिः शक्तिहस्ताश्च पट्टिसैः पट्टिसायुधाः परिघैश्च गदाभिश्च चक्रैश्च शुभदर्शनैः शतशश्च शतघ्नीभिः आयसैरपि मुद्गरैः घोरैः परश्वधैश्चैव भिन्दिपालैश्च राक्षसाः मुष्टिभिर्वज्रकल्पैश्च तलैरशनिसन्निभैः अभिजघ्नुः समासाद्य समन्तात् पर्वतोपमम् तेषामपि च संक्रुद्धः चकारकदनं महत् स ददर्श कपिश्रेष्ठम् अचलोपममिन्द्रजितो सोदयन्तम् अमित्रघ्नम् अमित्रान् पवनात्मजम् स सारथिमुवाचेदम् याहि यत्रैष वानरः क्षयमेष हि नः कुर्यात् राक्षसानाम् उपेक्षितः इत्युक्तः सारथिस्तेन ययौ यत्र स मारुतिः वहन् परमदुर्धर्षम् स्थितमिन्द्रजितं रथे सोऽभ्युपेत्य शरान् खड्गान् पट्टिसांश्च परश्वधान् अभ्यवर्षत दुर्धर्षः कपिमूर्ध्नि स राक्षसः तानि शस्त्राणि घोराणि प्रतिगृह्य स मारुतिः रोषेण महताविष्टः वाक्यं चेदमुवाचः युध्यस्व यदि शूरोऽसि रावणात्मजा दुर्मते वायुपुत्रं समासाद्य जीवन् न प्रतियास्यसि बाहुभ्यां प्रतियुध्यस्व यदि मे द्वन्द्वमाहवे वेगं सहस्व दुर्बुद्धे ततस्त्वं रक्षसां वरः हनुमन्तं जिघांसन्तं समुद्यतशरासनं रावणात्मजमाचष्टे लक्ष्मणाय विभीषणः यः स वासवनिर्जेता रावणस्यात्मसम्भवः स एष रथमास्थाय हनुमन्तं जिघांसति तमप्रतिमसंस्थानैः शरैः शत्रुविदारणैः जीवितान्तकरैर्घोरैः सौमित्रे रावणिं जहि इत्येवमुक्तस्तु तदा महात्मा विभीषणेनारिविभीषणेन ददर्श तं पर्वतसन्निकाशं रथे स्थितं भीमबलं नदन्तम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 86तमः सर्गः।